श्री गणेशाय नमः। अथ श्री महालक्ष्म्यै नमः। हिरण्यवर्णामिति पन्दशर्षस्य सुक्तस्य आनन्दकर्दमचिक्लित इन्दिरासुतारुषया श्रीरग्नेश्वेत्युभे देवते अध्यास्तिसो अनुष्ट्वा चतुर्थी बृहति पञ्चमी षष्ठौ त्रिष्टुभौ ततो अष्टानुष्ट्वा अन्त्या प्रस्तारपन्ति जपे विनियोगा। हरिः ओम्। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीं अनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहं अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहे श्रीर्मा देवी जुषतां तां सोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां यह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टाम् उदाराम तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां मृणे आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतो मां देवसखा कीर्तिष्य मनिनाश प्रादुर्भूतोऽसुराष्ट्रेऽस्मिन् कीर्तिं हृद्यं ददातु मे क्षत्रिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निरुणुद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां ताम् इह उपये श्रियं मनसः काममाकुतिं वाचः सत्यं श्रीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भवकर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः स्रजन्तु स्निग्धानि चिक्लितवस मे गृहे निज देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीं अनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो अश्वानविन्दयं पुरुषानहं यः शुचि प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत पद्मानने पद्मवुरु पद्माक्षि पद्मसंभवे तन्मे भजसि पद्माक्षि येन सौख्यलभाम्यहं पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विश्वमनोऽनुकूले त्वत्पादपद्मं मयि सनिधस्त्व सरसीजनील सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोते त्रिभुवनभूतिकरी प्रसीदमह्यम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवि सर्वकामांशदेहि मे पुत्रपौत्रं धनं धान्यं हस्त्यश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनं अग्ने धनं वायु धनं सूर्यो धनं वसो
धनम इंद्रो बृहस्पतिर्वरुणो धनमस्तु मे श्रीर्वर्चस्वमायुष्यमारोग्य मा विधा शोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायो ऋणरोगादिदारिद्रपापशतपमृत्यवा भयशोकमनस्तापा नश्यन्तु मम सर्वदा हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीं अनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहं अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहे श्रीर्मा देवी जुषतां तां सोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां यह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टाम् उदाराम् तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतो मां देवसखा कीर्तिष्य मनिनास प्रादुर्भूतोऽसुराश्रयस्मिन् कीर्तिं हृद्यं ददातु मे क्षत्रिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णुद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां ताम् इह उपये श्रियं मनसः काममाकुतिं वाचः सत्यं श्रीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः स्रजन्तु स्निग्धानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीं अनपगामिनीं यस्यां हिरण्यं प्रभूतम् गावो दास्यो अश्वानविन्दयं पुरुषानहं या शुचि प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत पद्मानने पद्मवुरु पद्माक्षि पद्मसंभवे तन्मे भजसि पद्माक्षि येन सौख्यलभाम्यहं पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विश्वमनोऽनुकूले त्वत्पादपद्मं मयि सनिधस्त्व सरसीजनिले सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोदे त्रिभुवनभूतिकरी प्रसीदमह्यम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवि सर्वकामांश देहि मे पुत्रपौत्रं धनं धान्यं हस्त्यश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनम् अग्ने धनं वायु धनं सूर्यो धनं वसो धनं इन्द्रो बृहस्पतिर्वरुणो धनमस्तु मे श्रीर्वर्चस्वमायुष्यमारोग्य मा विधा शोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं
शत संवत्सरं दीर्घमायो ऋण रोगादि दारिद्र पाप शतप मृत्युवा भय शोक मनस्ताप नश्यन्तु मम सर्वदा हरिः ओम। हिरण्यवर्णां हरिणीं सुवर्ण रजत स्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीं अनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहं अश्वपुर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहे श्रीर्मा देवी जुषतां तां सोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां यह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टाम् उदाराम तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसो अधियातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतो मां देवसखा कीर्तिष्य मनिनास प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिं हृद्दिं ददातु मे क्षत्रिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णुद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां ताम् इह उपये श्रियं मनसः काममाकुतिं वाचः सत्यं श्रीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः स्रजन्तु स्निग्धानि चिकलितवस मे गृहे निज देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीं अनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो अश्वानविन्देयं पुरुषानहं या शुचि प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत पद्मानने पद्मवुरु पद्माक्षि पद्मसंभवे तन्मे भजसि पद्माक्षि येन सौख्यलभाम्यहं पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विश्वमनोऽनुकूले त्वत्पादपद्मं मयि सनिधस्त्व सरसीजनीले सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीदमह्यम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवि सर्वकामांश देहि मे पुत्रपौत्रं धनं धान्यं हस्त्यश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनम् अग्नि धनं वायु धनं सूर्यो धनं वसु धनं इन्द्रो बृहस्पतिर्वरुणो धनमस्तु मे श्रीर्वर्चस्वमायुष्यमारोग्य मा विधा शोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायो ऋणरोगादिदारिद्र्यपापशतपमृत्युवा भयशोकमनस्ताप नश्यन्तु मम सर्वदा हरिः ओम।
हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीं अनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहं अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहे श्रीर्मा देवी जुषतां तां सोऽस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां इह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टाम् उदाराम तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां मृणे आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतो मां देवसखा कीर्तिष्य मनिनाश प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिं हृद्यं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां ताम् इह उपये श्रियं मनसः काममाकुतिं वाचः सत्यं श्रीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भवकर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः स्रजन्तु स्निग्धानि चिक्लितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीं अनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो अश्वानविन्देयं पुरुषानहं यः शुचि प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत पद्मानने पद्मवुरु पद्माक्षि पद्मसंभवे तन्मे भजसि पद्माक्षि येन सौख्यलभाम्यहं पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विश्वमनोऽनुकूले त्वत्पादपद्मं मयि सनिधस्त्व सरसीजनीले सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोते त्रिभुवनभूतिकरी प्रसीदमह्यम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवि सर्वकामांशदेहि मे पुत्रपौत्रं धनं धान्यं हस्त्यश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनं अग्नि धनं वायु धनं सूर्यो धनं वसु धनं इन्द्रो बृहस्पतिर्वरुणो धनमस्तु मे श्रीर्वर्चस्वमायुष्यमारोग्य मा विधा शोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायु ऋणरोगादिदारिद्र्यपापशतपमृत्यवा भयशोकमनस्ताप नश्यन्तु मम सर्वदा हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीं अनपगामिनीं
यस्याम हिरण्यं विन्देयं गामश्वं पुरुषानहं अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहे श्रीर्मा देवी जुषतां तां सोऽस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां यह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टाम् उदाराम तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसो अधियातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतो मां देवसखा कीर्तिष्य मनिनास प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिं हृद्धिं ददातु मे क्षुत्रिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निरुणुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां ताम् इह उपये श्रियं मनसः काममाकुतिं वाचः सत्यं श्रीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः स्रजन्तु स्निग्धानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं यातवेदोम आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीम् अनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो अश्वानविन्देयं पुरुषानहं यः शुचि प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत पद्मानने पद्मवुरु पद्माक्षि पद्मसंभवे तन्मे भजसि पद्माक्षि एन सौख्यलभाम्यहं पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विश्वमनोऽनुकूले त्वत्पादपद्मं मयि सनिधस्त्व सरसीजनीले सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोते त्रिभुवनभूतिकरी प्रसीदमह्यम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवि सर्वकामांश देहि मे पुत्रपौत्रं धनं धान्यं हस्त्यश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनं अग्नि धनं वायु धनं सूर्यो धनं वसु धनं इन्द्रो बृहस्पतिर्वरुणो धनमस्तु मे श्रीर्वर्चस्वमायुष्यमारोग्य मा विधा शोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायु ऋणरोगादिदारिद्र्यपापशतपमृत्यवा भयशोकमनस्ताप नश्यन्तु मम सर्वदा हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीम् अनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहं अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहे श्रीर्मा देवी जुषतां
ताम सोस्मिताम हिरण्य प्राकाराम आर्द्राम ज्वलंतिम तृप्ताम तर्पयंतिम पद्मे स्थिताम पद्मवर्णाम ताम यवैश्रियम चंद्राम प्रभासाम यशसा ज्वलंतिम श्रियम लोके देवजुष्टाम उदाराम ताम पद्मिनिमिम शरणमहं प्रपद्धे अलक्ष्मिर्मे नश्यतां त्वां मृणे आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मिः उपैतो मां देवसखा कीर्तिष्य मनिनाश प्रादुर्भूतोऽसुराश्रयस्मिन् कीर्तिं हृद्यं ददातु मे क्षुत्रिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निरुणुद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां ताम् इह उपैश्रियं मनसः काममाकुतिं वाचः सत्यं श्रीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भवकर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः स्रजन्तु स्निग्धानि चिक्लितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं यातवेदोम आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं यातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीं अनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो अश्वानविन्दयं पुरुषानहं या शुचि प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत पद्मानने पद्मवुरु पद्माक्षि पद्मसंभवे तन्मे भजसि पद्माक्षि एन सौख्यलभाम्यहं पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विश्वमनोऽनुकूले त्वत्पादपद्मं मयि सनिधस्व सरसीजनीले सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीदमह्यम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवि सर्वकामांश देहि मे पुत्रपौत्रं धनं धान्यं हस्त्यश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनं अग्ने धनं वायु धनं सूर्यो धनं वसु धनं इन्द्रो बृहस्पतिर्वरुणो धनमस्तु मे श्रीर्वर्चस्वमायुष्यमारोग्य मा विधा शोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायो ऋणरोगादिदारिद्र्यपापशुतपमृत्यवा भयशोकमनस्ताप नश्यन्तु मम सर्वदा हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीम् अनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहं अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहे श्रीर्मा देवी जुषतां तां सोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां ताम् इह उपहे श्रियं
चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टां उदाराम तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतो मां देवसखा कीर्तिष्य मनिनाश प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिं हृद्यं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निरुणुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां ताम् इह उपये श्रियं मनसः काममाकुतिं वाचः सत्यं सीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं आपः स्रजन्तु स्निग्धानि चिक्लितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं यातवेदोम आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीं अनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो अश्वानविन्दयं पुरुषानहं या शुचि प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत पद्मानने पद्मवुरु पद्माक्षि पद्मसंभवे तन्मे भजसि पद्माक्षि एन सौख्यलभाम्यं पद्मानने पद्मवि पद्मपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विश्वमनोऽनुकूले त्वत्पादपद्मं मयि सनिधस्व सरसीजनीले सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीदमह्यम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवि सर्वकामांशदेहि मे पुत्रपौत्रं धनं धान्यं हस्त्यश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनं अग्ने धनं वायु धनं सूर्यो धनं वसु धनं इन्द्रो बृहस्पतिर्वरुणो धनमस्तु मे श्रीर्वर्चस्वमायुष्यमारोग्य मा विधा शोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायु ऋणरोगादिदारिद्र्यपापशुतपमृत्यवा भयशोकमनस्ताप नश्यन्तु मम सर्वदा हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीम् अनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहे श्रीर्मा देवी जुषतां तां सोऽस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां इहवये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टाम् उदाराम तां पद्मिनीं शरणमहं प्रपद्ये
अलक्ष्मीर्मे नश्यतां त्वामृणे आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतो मां देवसखा कीर्तिष्यमनिना स प्रादुर्भूतो सुराष्ट्रे अस्मिन् कीर्तिं हृद्यं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निरुणुद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां ताम् इह उपये श्रियं मनसः काममाकुतिं वाचः सत्यं सीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः स्रजन्तु स्निग्धानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीं अनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो अश्वानविन्दयं पुरुषानहं यः शुचि प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत पद्मानने पद्मवुरु पद्माक्षि पद्मसंभवे तन्मे भजसि पद्माक्षि एन सौख्यलभाम्यं पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विश्वमनोऽनुकूले त्वत्पादपद्मं मयि सनिधस्त्व सरसीजनिलय सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोते त्रिभुवनभूतिकरी प्रसीदमह्यम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवि सर्वकामांशदेहि मे पुत्रपौत्रं धनं धान्यं हस्त्यश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनम् अग्नि धनं वायु धनं सूर्यो धनं वसु धनं इन्द्रो बृहस्पतिर्वरुणो धनमस्तु मे श्रीर्वर्चस्वमायुष्यमारोग्य मा विधा शोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायु ऋणरोगादिदारिद्र्यपापशतपमृत्यवा भयशोकमनस्ताप नश्यन्तु मम सर्वदा हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीम् अनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहे श्रीर्मा देवी जुषतां तां सोऽस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां ताम् इह उपहे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टाम् उदाराम तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वामृणे आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या
अलक्ष्मी उपैतो मां देवसखा कीर्तिष्य मनिनास प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिं हृद्यं ददातु मे क्षत्रिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निरुणुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां ताम् इह उपये श्रियम् मनसः काममाकुतिं वाचः सत्यं श्रीमहि पशूनां रूपमन्नस्य मयी श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः स्रजन्तु स्निग्धानि चिक्लितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीं अनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो अश्वानविन्दयं पुरुषानहं या शुचि प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत पद्मानने पद्मवुरु पद्माक्षि पद्मसंभवे तन्मे भजसि पद्माक्षि एन सौख्यलभाम्यहं पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विश्वमनोऽनुकूले त्वत्पादपद्मं मयि सनिधस्त्व सरसीजनीले सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीदमह्यम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवि सर्वकामांशदेहि मे पुत्रपौत्रं धनं धान्यं हस्त्यश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनम् अग्ने धनं वायु धनं सूर्यो धनं वसो धनं इन्द्रो बृहस्पतिर्वरुणो धनमस्तु मे श्रीर्वर्चस्वमायुष्यमारोग्य मा विधा शोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायो ऋणरोगादिदारिद्र्यपापशतपमृत्यवा भयशोकमनस्ताप नश्यन्तु मम सर्वदा हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मीम् अनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहं अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहे श्रीर्मा देवी जुषतां तां सोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां इह उपहे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टाम् उदाराम तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधियातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतो मां देवसखा कीर्तिष्य मनिनास प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिं हृद्यं ददातु मे क्षत्रिपासामलां ज्येष्ठाम्
अलक्ष्मीं नाशयाम्यहम्। अभूतिं समृद्धिं च सर्वान् निर्णुदमे गृहात्। गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरी सर्वभूतानां ताम् इह उपये श्रियं। मनसः काममाकुतिं वाचः सत्यं श्रीमहि। पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः। कर्दमेन प्रजा भूता मयि संभव कर्दम। श्रियं वासय मे कुले मातरं पद्ममालिनीं। आपः स्रजन्तु स्निग्धानि चिकलितवस मे गृहे। निच देवीं मातरं श्रियं वासय मे कुले। आर्द्रां पुष्करिणीं पुष्टिं पिंगलां पद्ममालिनीं। चंद्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह। आर्द्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं। सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह। ताम् आवह जातवेदो लक्ष्मीं अनपगामिनीं। यस्यां हिरण्यं प्रभूतं गावो दास्यो अश्वानविन्दयं पुरुषानहं। या शुचि प्रयतो भूत्वा जुहुयादाज्यमन्वहं। सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत। पद्मानने पद्मवुरु पद्माक्षि पद्मसंभवे। तन्मे भजसि पद्माक्षि येन सौख्यलभाम्यहं। पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षि। विश्वप्रिये विश्वमनोऽनुकूले त्वत्पादपद्मं मयि सनिधस्त्व। सरसीजनीले सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे। भगवती हरिवल्लभे मनोदे त्रिभुवनभूतिकरी प्रसीद मह्यम्। अश्वदायी गोदायी धनदायी महाधने। धनं मे जुषतां देवि सर्वकामांशदेहि मे। पुत्रपौत्रं धनं धान्यं हस्त्यश्वादिगवेरथं। प्रजानां भवसि माता आयुष्मन्तं करोतु मे। धनं अग्नि धनं वायु धनं सूर्यो धनं वसु धनं इन्द्रो बृहस्पतिर्वरुणो धनमस्तु मे। श्रीर्वर्चस्वमायुष्यमारोग्य मा विधा शोभमानं महीयते। धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायो। ऋणरोगादिदारिद्र्यपापशतपमृत्यवा भयशोकमनस्ताप नश्यन्तु मम सर्वदा। हरिः ॐ। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह। ताम् आवह जातवेदो लक्ष्मीम् अनपगामिनीं। यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहं। अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं। श्रियं देवीमुपहे श्रीर्मा देवी जुषतां। तां सोऽस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं। पद्मे स्थितां पद्मवर्णां ताम् इह उपये श्रियं। चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टाम् उदाराम। तां पद्मिनीं शरणमहं प्रपद्ये। अलक्ष्मीर्मे नश्यतां त्वां ऋणे। आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः। तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या। अलक्ष्मीः उपैतो मां देवसखा कीर्तिष्य मनिना स प्रादुर्भूतो सुराश्रयस्मिन्। कीर्तिं हृद्यं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम्। अलक्ष्मीं नाशयाम्यहम्। अभूतिं समृद्धिं च सर्वान् निर्णुद मे गृहात्। गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं
ईश्वरी सर्वभूतानां ताम इह उपेश्रियं मनसः काममाकुतिं वाचः सत्यं सीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि संभव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं आपः स्रजन्तु स्निग्धानि चिकलितवसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिंगलां पद्ममालिनीं चंद्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आम आवह जातवेदो लक्ष्मीं अनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो अश्वानविन्दयं पुरुषानहं या शुचि प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत पद्मानने पद्मवुरु पद्माक्षि पद्मसंभवे तन्मे भजसि पद्माक्षि एन सौख्यलभाम्यहं पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विश्वमनोऽनुकूले त्वत्पादपद्मं मयि सनिधस्त्व सरसीजनीले सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोते त्रिभुवनभूतिकरी प्रसीद मह्यम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवी सर्वकामांशदेहि मे पुत्रपौत्रं धनं धान्यं हस्त्यश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनं अग्नि धनं वायु धनं सूर्यो धनं वसु धनं इन्द्रो बृहस्पतिर्वरुणो धनमस्तु मे श्रीर्वर्चस्वमायुष्यमारोग्य मा विधा शोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायो ऋणरोगादिदारिद्र्यपापशतपमृत्यवा भयशोकमनस्ताप नश्यन्तु मम सर्वदा हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीं अनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहं अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहे श्रीर्मा देवी जुषतां तां सोऽस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां इह उपहे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टाम् उदाराम तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतो मां देवसखा कीर्तिष्य मनिना स प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिं हृद्यं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निरुणुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीं ईश्वरी सर्वभूतानां ताम् इह उपेश्रियं मनसः काममाकुतिं वाचः सत्यं सीमहि पशूनां रूपमन्नस्य
मयि श्री श्रयतां यशः कर्दमेन प्रजा भूता मयि संभव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं आपः स्रजन्तु स्निग्धानि चिक्लित वसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिंगलां पद्ममालिनीं चंद्रां हिरण्मयीं लक्ष्मीं यात वेदोम आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं यात वेदोम आवह ताम आवह जात वेदो लक्ष्मीं अनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो अश्वानविन्दयं पुरुषानहं यहा शुचि प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत पद्मानने पद्मवुरु पद्माक्षि पद्मसंभवे तन्मे भजसि पद्माक्षि एन सौख्यलभाम्यं पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विश्वमनोऽनुकूले त्वत्पादपद्मं मयि सनिधस्त्व सरसीजनीले सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीदमह्यम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवि सर्वकामांशदेहि मे पुत्रपौत्रं धनं धान्यं हस्त्यश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनं अग्नि धनं वायु धनं सूर्यो धनं वसु धनं इन्द्रो बृहस्पतिर्वरुणो धनमस्तु मे श्रीर्वर्चस्वमायुष्यमारोग्य मा विधा शोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायु ऋणरोगादिदारिद्र्यपापशतपमृत्यवा भयशोकमनस्ताप नश्यन्तु मम सर्वदा हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीं अनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहं अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपहे श्रीर्मा देवी जुषतां तां सोऽस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां यह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टाम् उदाराम तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतो मां देवसखा कीर्तिष्य मनिना स प्रादुर्भूतो सुराश्रयस्मिन् कीर्तिं हृद्यं ददातु मे क्षत्रिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निरुणुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां ताम् इह उपये श्रियं मनसः काममाकुतिं वाचः सत्यं श्रीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि संभव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं
आपहस्रजन्तु स्निग्धानि चिकलित वसमे गृहे निच देवीं मातरं श्रियं वासहे मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिंगलां पद्ममालिनीं चंद्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीं अनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो अश्वानविन्दयं पुरुषानहं या शुचि प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत पद्मानने पद्मवुरु पद्माक्षि पद्मसंभवे तन्मे भजसि पद्माक्षि एन सौख्यलभाम्यं पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विश्वमनोऽनुकूले त्वत्पादपद्मं मयि सनिधस्त्व सरसीजनीले सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोदे त्रिभुवनभूतिकरी प्रसीदमह्यम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवि सर्वकामांशदेहि मे पुत्रपौत्रं धनं धान्यं हस्त्यश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनं अग्नि धनं वायु धनं सूर्यो धनं वसो धनं इन्द्रो बृहस्पतिर्वरुणो धनमस्तु मे श्रीर्वर्चस्वमायुष्यमारोग्य मा विधा शोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायो ऋणरोगादिदारिद्र्यपापशतपमृत्यवा भयशोकमनस्ताप नश्यन्तु मम सर्वदा हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीं अनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहं अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहे श्रीर्मा देवी जुषतां तां सोऽस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां यह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टाम् उदाराम तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखा कीर्तिष्य मनिना स प्रादुर्भूतोऽसुराश्रयस्मिन् कीर्तिं हृद्यं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निरुणुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां ताम् इह उपये श्रियं मनसः काममाकुतिं वाचः सत्यं श्रीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं आपहस्रजन्तु स्निग्धानि चिकलित वसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिंगलां पद्ममालिनीं
चंद्राम हिरण्मयीम लक्ष्मीम यात वेदोम आवह आर्द्राम यः करणीम यष्टिम सुवर्णाम हेममालिनीम सूर्याम हिरण्मयीम लक्ष्मीम यात वेदोम आवह आम आवह यात वेदो लक्ष्मीम अनपगामिनीम यस्याम हिरण्यम प्रभूतम गावो दास्यो अश्वानविन्दयम् पुरुषानहम् यहा शुचि प्रयतो भूत्वा जुहुयादाज्यमन्वहम् सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत पद्मानने पद्मवुरु पद्माक्षि पद्मसंभवे तन्मे भजसि पद्माक्षि एन सौख्यलभाम्यहम् पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विश्वमनोऽनुकूले त्वत्पादपद्मं मयि सनिधस्त्व सरसीजनीलय सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीदमह्यम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवि सर्वकामांश देहि मे पुत्रपौत्रं धनं धान्यं हस्त्यश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनं अग्नि धनं वायु धनं सूर्यो धनं वसु धनं इन्द्रो बृहस्पतिर्वरुणो धनमस्तु मे श्रीर्वर्चस्वमायुष्यमारोग्य मा विधा शोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायु ऋणरोगादिदारिद्र्यपापशतपमृत्यवा भयशोकमनस्तापा नश्यन्तु मम सर्वदा हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीं अनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहं अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहे श्रीर्मा देवी जुषतां तां सोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां यह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टाम् उदाराम् तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतो मां देवसखा कीर्तिष्य मनिनाश प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिं हृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निरुणुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां ताम् इह उपये श्रियं मनसः काममाकुतिं वाचः सत्यं श्रीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भवकर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः स्रजन्तु स्निग्धानि चिकलितवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं यातवेदोम आवह आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं
ज्ञातवेदोम आवह ताम आवह ज्ञातवेदो लक्ष्मीम अनपगामिनीम यस्याम हिरण्यम प्रभूतम गावो दास्यो अश्वानविन्देयम् पुरुषानहम् यहा शुचि प्रयतो भूत्वा जुहुयादाज्यमन्वहम् सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत पद्मानने पद्मवुरु पद्माक्षि पद्मसंभवे तन्मे भजसि पद्माक्षि एन सौख्यलभाम्यहम् पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विश्वमनोऽनुकूले त्वत्पादपद्मं मयि सनिधस्त्व सरसीजनीले सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीदमह्यम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवि सर्वकामांशदेहि मे पुत्रपौत्रं धनं धान्यं हस्त्यश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनं अग्नि धनं वायु धनं सूर्यो धनं वसो धनं इन्द्रो बृहस्पतिर्वरुणो धनमस्तु मे श्रीर्वर्चस्वमायुष्यमारोग्य मा विधा शोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायो ऋणरोगादिदारिद्र्यपापशतपमृत्यवा भयशोकमनस्तापा नश्यन्तु मम सर्वदा हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं ज्ञातवेदोम आवह ताम आवह ज्ञातवेदो लक्ष्मीं अनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहं अश्वपुर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहे श्रीर्मा देवी जुषतां तां सोऽस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां यह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टाम् उदाराम् तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां मृणे आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतो मां देवसखा कीर्तिष्य मनिनाश प्रादुर्भूतोऽसुराश्रयस्मिन् कीर्तिं हृद्यं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निरुणुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरी सर्वभूतानां ताम् इह उपये श्रियं मनसः काममाकुतिं वाचः सत्यं श्रीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भवकर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः स्रजन्तु स्निग्धानि चिकलितवस मे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं ज्ञातवेदोम आवह आर्द्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं ज्ञातवेदोम आवह ताम् आवह ज्ञातवेदो लक्ष्मीं अनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो अश्वानविन्देयं
पुरुषानहं याशुचि प्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपेत पद्मानने पद्मवुरु पद्माक्षि पद्मसंभवे तन्मे भजसि पद्माक्षि एन सौख्यलभाम्यं पद्मानने पद्मविपद्मपद्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विश्वमनोऽनुकूले त्वत्पादपद्मं मयि सनिधस्त्व सरसीजनीले सरोजहस्ते धवलतरांशुकगन्धबाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीदमह्यम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवि सर्वकामांशदेहि मे पुत्रपौत्रं धनं धान्यं हस्त्यश्वादिगवेरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनं अग्ने धनं वायु धनं सूर्यो धनं वसु धनं इन्द्रो बृहस्पतिर्वरुणो धनमस्तु मे श्रीर्वर्चस्वमायुष्यमारोग्य मा विधा शोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायो ऋणरोगादिदारिद्र्यपापशतपमृत्यवा भयशोकमनस्ताप नश्यन्तु मम सर्वदा न क्रोधो न च मात्सर्यं न लोभो न शुभामति भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत ॐ महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् विष्णुपत्नीं क्षमा देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभां वैनतेय सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः आनन्दः कर्दमः श्रिदः चिक्लित इति विश्रुतः ऋषयस्य प्रिया पुत्रा मयि श्रीर्देवी देवता ॐ महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। अध्यात्मावर अशीच माहिती मिळवण्यासाठी देव माझा चॅनलला सबस्क्राईब करा।